श्रीमते रामानुजाय नमः। श्रीमद्वराहमिहिरमणये नमः। अद्य वयं नाट्यशास्त्रस्य कथा पश्यामः। कलानां नाट्यशास्त्रं बहु प्रसिद्धम्। कृतयुगस्य अन्तिमकाले जनानां रजोगुणम् अधिकम् अभवन्। अतः इन्द्रः ब्रह्मम् अपृच्छत्, मनोरञ्जनार्थं द्रष्टुं श्रोतुं च किमपि कृपया ददातु इति। अतः ब्रह्मदेवः भरताय नाट्यशास्त्रं दत्तवान्। नाट्यशास्त्रं पञ्चमो वेदः। ब्रह्मः ऋग्वेदात् पठ्यम् अनयत्, यजुर्वेदात् अभिनयम् अनयत्, सामवेदात् गीतम् अनयत्, अथर्वणवेदात् रसम् अनयत्। ब्रह्मः उक्तवान्, हे भरत, त्वं तव पुत्रेभ्यः नाट्यशास्त्रं पाठयतु इति। भरतमुनिः अपि सम्यक् नाट्यशास्त्रं पाठितवान्। ब्रह्मः उक्तवान्, त्वम् इन्द्रध्वजोत्सवे नाट्यं नृत्यतु इति। भरतमुनिः अपि समुद्रमथनं कथा नाट्यं कृतवान्। देवाः बहु सन्तोषमभवन्। अतः ते भरतमुनेः उपहाराः दत्तवान्। परन्तु असुराः कोपेन कोलाहलं कृतवन्तः। अतः इन्द्रः जर्जरेण असुरान् चूर्णितवान्। एतत् सम्भवानन्तरं भरतमुनिः जनेभ्यः उपदेशं दत्तवान्। किम् उपदेशम्? व्यासङ्गेन नाट्यं पश्यति चेत् सन्तोषं भवति। नाट्यशास्त्रस्य कथा कथमासीत्? श्रीमते रामानुजाय